बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्। बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्।
बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्
नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां
सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्
बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्
नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्यां
सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम्
सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम् बालार्कारुणकान्तिर्वामे बालां वहन्नङ्के लसदिन्दीवरहस्तां गौराङ्गीं रत्नशोभाढ्याम् सङ्कटहरणः पायात् सङ्कटपूगात् गजाननो नित्यम्